श्री आञ्जनेय अष्टोत्तरशतनामस्तोत्रम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः, तत्त्वज्ञानप्रदः सीतादेवी मुद्राप्रदायकः, अशोकवणिकाच्छेत्ता सर्वमायाविभञ्जनः, सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः, परविद्यापरिहारः परशौर्यविनाशनः, परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः, सर्वग्रहविनाशी च भीमसेन सहायकृत्, सर्वदुःखहर सर्वलोकचारी मनोजवः, पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्, सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा, कपीश्वरो महाकायः सर्वरोगहरप्रभुः, बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः, कपिसेनानायकश्च भविष्यच्चतुराननः, कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्, सञ्चलद्वालसन्नद्धलम्बमानशिकोज्ज्वलः, गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः, कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः, सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्, वानरः केसरीसुतः सीताशोकनिवारकः, अञ्जनागर्भसम्भूतो बालार्कः सदृशाननः, विभीषणप्रियकरो दशग्रीवकुलान्तकः, लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः, चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः, अक्षहन्ता काञ्चनावः पञ्चवक्त्रो महातपः, लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः, गन्धमादनशैलस्थो लङ्कापुरविदाहकः, सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः, सुरार्चितो महातेजा रामचूडामणिप्रदः, कामरूपी पिङ्गळाक्षो वार्धीमैनाकपूजितः, कबळीकृतमार्ताण्डमण्डलो विजितेन्द्रियः, रामसुग्रीवसन्धाता महिरावणमर्दनः, स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः, चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः, सञ्जीवननघाहर्ता शुचिवाग्मी दृढव्रतः, कालनेमी प्रमथनो हरिमर्कटमर्कटः, दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत्, योगी रामकथालोलः सीतान्वेषणपण्डितः, वज्रदंश्रो वज्रनखो रुद्रवीर्यसमुद्भवः, इन्द्रजित्प्रहितामोघब्रह्मास्त्रविनिवारकः, पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः, दशबाहुलोकपूज्यो जाम्बवन्प्रीतिवर्धनः, सीतासमेत श्रीरामपादसेवाधुरन्धरः, इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। इति श्रीमदाञ्जनेयाष्टोत्तरशतनामस्तोत्रम्।